वाचन्नस्य ददात्वनेक ग्रणः त्रैलोक्यदीपोर्विः स्वागतं सर्वेषां भवतां छात्राणाम् अस्मिन् पाठ्यक्रमे। अद्य पाठस्य विषयः भवति ज्योतिषगणितं पञ्चमं पत्रं, तत्र पञ्चस्य पत्रस्य संख्या भवति नवमं पञ्चसिद्ध्यान्तिकायामेव। अध्यायः भवति त्रिंशः, शिष्यधीवृद्धिदम् इति विषयः। अस्य पाठ्यक्रमस्य उद्देश्यम्, अस्य पाठस्य सन्ति निम्नलिखितानि उद्देश्यानि। सिद्धान्तपरम्परायाम् आचार्यलल्लाचार्यस्य अध्ययनेन छात्राः दक्षाः भविष्यन्ति। शिष्यधीवृद्धिदग्रन्थस्य वैशिष्ट्यं प्रतिपादितं भवति। पञ्चसिद्धान्तिकायाः परवर्तिग्रन्थेषु प्रभावः अस्य ग्रन्थस्य कः इति ज्ञातुं शक्यते। ज्योतिषशास्त्रीयविविधसिद्धान्तानां पूर्णं ज्ञानं भविष्यति। परिचयः। ज्योतिषशास्त्रस्य सिद्धान्तपरम्परा अत्यन्तं प्राचीना वर्तते। तत्र काले काले बहवः आचार्याः ग्रन्थकर्तारश्च अभवन्, यैः स्वीयप्रतिभया शास्त्रस्यास्य विस्तारः कृतः। तेषु एव प्रमुखः भवति आचार्यः लल्लः। पञ्चसिद्धान्तकादुरनुसारेण पञ्चग्रन्थानां नामानि पूर्वमेव तत्र उक्तानि सन्ति। पौलिशसिद्धान्तः, रोमकसिद्धान्तः, वसिष्ठसिद्धान्तः, सौरसिद्धान्तः, पैतामहसिद्धान्तः इति। अत्र एतेषु सिद्धान्तेषु सूर्यसिद्धान्तस्य प्रतिष्ठा अन्यापेक्षया अत्यन्तम् अधिका विद्यते। अद्य अत्यन्तम् उपयुक्तः अयं ग्रन्थः। गच्छत्सु कालेषु सूर्यसिद्धान्त, वसिष्ठसिद्धान्त, रोमकसिद्धान्त, लोमशसिद्धान्त, ब्रह्मसिद्धान्तनाम्नः पञ्चसिद्धान्ताः प्रसिद्धिं गताः। एते सर्वेपि पौरुषेयाः इति उद्घोषिताः। कालक्रमेण सिद्धान्तज्योतिषे आर्यभटस्य कालः समायातः। एतेषां प्रायशः एतस्य आर्यभटस्य कालः 670-400 ख्रिस्ताब्दः आसीत्। स्व आयुषः 23तमे वर्षे 1500 ख्रिस्ताब्दे आचार्येण अनेन आर्यभटीयनाम्ना ग्रन्थः प्रणीतः। तद्यथा कालक्रियापादे तेनैव उल्लिख्यते, षष्ट्यानां षष्टिर्यदा व्यतीताः त्रयश्च युगपादाः 20 अब्दाः तदा यः मम जन्मनो अतीताः इति स्पष्टं तेन उक्तम्। आर्यभटीयस्य 4 पादाः भवन्ति, गीतिकापादः, गणितपादः, कालक्रियापादः, गोलपादश्च इति। आर्यभटेन संख्यानिरूपणे अत्यन्तं वैशिष्ट्यं विहितं विद्यते। तदनुरोधेन तत्र अक्षोपरि भूमेः भ्रमणमपि तेन सङ्केतितम्। आर्यभटसिद्धान्तात् परं त्रयः पक्षाः तत्र समागताः, आर्यसिद्धान्तः, सौरसिद्धान्तः, ब्रह्मसिद्धान्तः इति। अस्यामेव परम्परायाम्, आर्यभटशिष्यपरम्परायां लल्लाचार्यस्य स्थानम् अत्यन्तं महत्त्वपूर्णं वर्तते। शिष्यधीवृद्धिदनिर्माणस्य कारणं स्वयमेव लल्लेन प्रतिपादितं यत् नत्वा ब्रह्महरित्रिनेत्र इत्यादिकम् उक्त्वा आर्यभटस्य सिद्धान्तः लोके सम्यक् न प्रकाशितः विद्यते, तस्य प्रकाशनार्थमेव अनेन ग्रन्थः अकारी इति एतेन स्पष्टम् उल्लिखितम्। तेन कारणेन लल्लाचार्यकालिकाः प्राचीना वा आर्यभटशिष्या एव अन्ये आसन् इति अनुमीयते। लल्लस्य जन्मकालविषये मतद्वयं प्रवर्तितं विद्यते। महामहोपाध्याय सुधाकरद्विवेदी
महोदयानां मतानुसारेण एतस्य जन्मकालः एकविंशत्यधिकचतुश्शतमितशककालः भवति. भारतीयज्योतिष इति ग्रन्थस्य कर्ता शङ्करबालकृष्णदीक्षितमहोदयः यः विद्यते तस्य मतानुरोधेन अस्य जन्मकालः षष्ट्यधिकपञ्चशततमशकः अभवत्. उभाभ्यां विद्वद्भ्यां इत्यादिभिः स्वनिर्धारितकालः प्रमाणीक्रियते, किन्तु ग्रन्थवैशिष्ट्यानुरोधेन प्रतीयते यत् एषः ग्रन्थः आर्यभटीयग्रन्थनिर्माणात् प्रभूतकालात् परमेव अभवत् इति. तत्कारणम् इदं यत् आर्यभटीये लल्लप्रणीतः बीजसंस्कारः दृश्यते. यद्यपि आर्यभटात् परम् अनेके ग्रन्थकर्तारः आसन्, तथापि लल्लाचार्येणैव आर्यभटग्रन्थम् अनुसृत्य स्वीयग्रन्थः रचितः. यतः बीजसंस्कारः दृग्गणितयोग्यतासम्पादनार्थम् आर्यभटेन अस्मिन् ग्रन्थे क्रियते. अनुमीयते यत् भट्टग्रन्थे ग्रहानयने एवम् आर्यभटेन अक्षोपरि पृथिव्याः भ्रमणं निर्दिष्टं, तस्य खण्डनं लल्लेन मिथ्याध्यानाध्याये स्वग्रन्थे एवं रीत्या कृतं यथा प्रोक्तञ्च वर्तते. यदि च भ्रमति क्षमा तदा स्वकुलालयं कथमवाप्नुयुः खगाः. अत्र गुरोः सिद्धान्तः तज्जीवनकाले एव तच्छिष्येण कथं खण्ड्यते इति विचारणीयम्. अथ सिद्धान्तपरम्परायां शिष्यधिवृद्धिदस्य महन्महत्त्वं वरीवर्ति. अतः अस्यैव ग्रन्थस्य सामान्यपरिचयनिरूपणं वैशिष्ट्यञ्च पाठेऽस्मिन् अत्र विधीयते. पारिभाषिकपदानि: धीः बुद्धिः, स्फुटं स्पष्टम्, अहर्गणः दिनानां समूहः, घस्रं दिनं, मधुः चैत्रमासः, श्मा पृथिवी, भगणः द्वादशराशिसमूहः, त्रिखगैः त्र्यधिकसप्तशतं. शिष्यधिवृद्धिग्रन्थस्य परिचयः: आचार्यलस्य पाण्डित्यं ग्रन्थेऽस्मिन् स्पष्टतया प्रतिभाति. ग्रन्थस्यास्य वैशिष्ट्यविषये महामहोपाध्यायसुधाकरद्विवेदीमहोदयैः एवम् उक्तं यत् यथा पठनपाठनयोग्य अध्यापकानां तत्र पठनपाठयोग्य अध्यायक्रमं यथा विरचय्य बहूनत्र सिद्धान्तप्रकारान् विशदीकृत्य त्रिस्कन्ध विद्या कुशलः त्रिस्कन्धविद्याकुशलैकमल्लो लल्लो बभूव इति शिष्यधिवृद्धिद. तस्मादेव महामहोपाध्याय सुधाकरद्विवेदीमहोदयैः त्रिस्कन्धविद्यामल्लः इति अयं लल्लः तैः प्रशंसितः विद्यते. इदमेव तन्त्रं समधीत्य जातबोधेन भास्करेण एतस्य ग्रन्थस्य सिद्धान्तशिरोमणिग्रन्थे विमर्शः कृतः. बहुषु अध्यायेषु विद्यमानानां तत्र विषयाणाम् उल्लेखं कृत्वा तेन एतादृशरीत्या विशेषतया खण्डनं क्रियते. वृत्तफलं परिधिगुणं पृष्ठफलं न भवति. उत्क्रमज्जया वलनं धिक्कर्म च न समीचीनं. नित्य रविगति लिप्तासम स्वीयचरार्धासमो यत्र विषये निरीक्षविषय उदयासवः भवन्ति, यस्य राशेः ग्रहशीघ्रगतिफलं न समीचीनं. सितांशादिविधिं विहाय शुक्लसाधनं न स्फुटमिति
यद्यपि एतानि खण्डनानि समीचीनानि तथापि लल्लसिद्धान्तः आर्यभटसिद्धान्तात् लल्लसिद्धान्तः आर्यभटसिद्धान्तेभ्यो बहवः तत्र लल्लसिद्धान्ते आर्यभटसिद्धान्तात् बहवो विशेषाः तत्र विद्यन्ते. मृदूच्चसहितः मध्यो मध्यकेन्द्रं तस्मात् मन्दफलं साध्यं तथा मन्दे मध्येनैव शीघ्रोच्चं शीघ्रकेन्द्रं ततः शीघ्रफलं साध्यं. सम्पूर्णाभ्यां मृदुचलफलाभ्यां संस्कृतौ मध्यौ बुधशुक्रौ स्फुटौ भवतः. तत्रापि स्फुटशुक्रो रवेः परमेण मन्दफलेन दलीकृतेन हीनः अतिस्फुटशुक्रः स्यादिति तथा सूर्योच्चेन रहितं बुधशीघ्रोच्चं रविकेन्द्रं प्रकल्प्य तस्मात् रविमन्दफलं समागच्छति. तेन रविवत् पूर्वानीतः स्पष्टकुजः संस्कार्यः तदा अतिस्फुरस्परिस्फुटः कुजः स्यादिति बुधशुक्रयोः कुजस्य च विलक्षणा स्पष्टीक्रिया अत्र अभीता ग्रन्थकृता. इदं कस्य मतमिति न ज्ञायते. लल्यस्य चन्द्रशृङ्गोन्नत्यधिकारे चन्द्रशुक्लसाधनम् उत्क्रमज्जया तत्र वस्तुतः अतीवसमीचीनतया गोलयुक्तयुक्तं तत्र प्रतिपादितं. शिष्यधिवृद्धितग्रन्थस्य पाण्डुलिपयः सम्पूर्णानन्दसंस्कृतविश्वविद्यालयस्य सरस्वतीभवने प्राप्ताः वर्तन्ते. तत्र अधोलिखितरूपेण तत्र विवरणं विद्यते. पत्रसङ्ख्यादिकं पत्रसङ्ख्या आकारः इत्यादि सर्वेपि विषयाः अत्र एवं रीत्या तत्र निर्दिष्टाः भवन्ति. अथ ग्रन्थस्यास्य प्रकाशनमपि सम्पूर्णानन्दसंस्कृतविश्वविद्यालयस्य प्रकाशनविभागतः 81 क्रिस्ताब्दे जातं. तस्य सम्पादकाः चन्द्रमापाण्डेयमहोदयाः आसन्. ग्रन्थोऽयम् अद्यापि अनुपलब्ध एव वर्तते. शिष्यधिवृद्धिग्रन्थस्य स्वरूपं शिष्यधिवृद्धिदमिति नामधेयस्य ग्रन्थस्य यस्वरूपं सम्प्रति प्राप्यते तदनुसारेण तु तत्र 15 सिद्धान्तस्य सर्वेषां विषयाणां पल्लवनं विवेचनं वर्णनं चात्र ग्रन्थे कृतं विद्यते. ग्रन्थे अध्यायविवरणम् एतत् अधोनिर्दिष्टक्रमेण विद्यते. शिष्यधिवृद्धग्रन्थे तत्र एवं क्रमेण अध्यायाः निरूपिताः. मध्यमाधिकारः यत्र 63 विद्यन्ते. स्फुटगत्यध्यायः यत्र 27 स्पष्टाधिकारः 26 त्रिप्रश्नाधिकारे 55 चन्द्रग्रहणाधिकारे 35 सूर्यग्रहणाधिकारे 17 पर्वसम्भवाधिकारे 11 ग्रहोदयास्ताधिकारे 12 चन्द्रछायाधिकारे 5 इन्दुशृङ्गोन्नत्यधिकारे 17 ग्रहयुत्यधिकारे 20 भग्रहयुत्यधिकारे 22 महापाताधिकारे 12 उत्तराधिकारे 23 अनन्तरम् अन्ते गोलाध्यायश्च विद्यते. अथ ग्रन्थस्य गोलाध्याये सन्ति 14 अतः ग्रन्थस्यास्य भागद्वयं वक्तुं शक्यते, गणितभागः गोलभागश्च इति. गणितभागे 14 गोलभागे च चतुर्दशाध्यायः. अथ गणितभागोपरि विवरणमिति भाष्यं भास्कराचार्यैः लिखितं. गोलाध्यायान्तर्गते अध्यायानां विवरणम् इत्थं विद्यते. नीचोच्चवृत्तभङ्गिः 15 सन्ति. छेद्यका अध्याये 4 खगोलप्रबन्धाध्याये 4 भगोलबन्धाध्याये 7 ग्रहगोलबन्धाध्याये 4 सामान्यगोलबन्धाध्याये 14 गोलबन्धाध्याये 3 मध्यगतिवासनाध्याये 50 भूगोलाध्याये 12 ग्रहप्रबन्ध ग्रहभ्रमण
विवर्षाध्याये एकत्रिंशत् श्लोकाः, भुवनकोशाध्याये पञ्चचत्वारिंशत्, मिथ्याज्ञानाध्याये एकोनपञ्चाशत्, यन्त्राध्याये चतुःपञ्चाशत्, प्रश्नाध्याये त्रयोविंशति श्लोकाश्च सन्ति। शिष्यधिवृद्धिते ग्रन्थस्य गणितभागस्य वैशिष्ट्यानि। शिष्यधिवृद्धिते गणितभागे सन्ति चतुर्दशाध्यायाः, तत्र विविधाः विषयाः लल्लाचार्येण प्रतिपादितास्सन्ति। तेषु प्रमुखानां महत्त्वपूर्णविषयाणां परिशीलनम् अत्र विधीयते। तद्यथा आदौ कस्यापि सिद्धान्तस्य अर्गण, कस्मिन्नपि सिद्धान्तग्रन्थे अर्गणः आदौ आनीयते। शिष्यधिवृद्धिते तत्र शिष्यधिवृद्धितग्रन्थे तन्त्रपद्धत्या अर्गणानयनं क्रियते। एवं प्रकारेण तत्र प्रतिपाद्यते, यथा मूलश्लोके यावन्न वेषं रजति प्रभाकरः तावन्न पूर्वम् इत्यादि प्रकारेण तत्र अर्गणसाधनक्रमः तत्र प्रतिपाद्यते। अत्र मधोस्थितादेरिति चैत्रादेः आरभ्य याः स्थितयः अतीताः तदनुरोधेन ताः शुद्धिविहीनाः कर्तव्याः। पृथग् रुद्राहताः पूर्वानीतशेषसहिताः त्रीखगैः तत्र यत्फलं लभ्यते तेन ऊनाः शुद्धिविहीनास्तिथयः वर्षगणः भवति। एतदनन्तरं मध्यग्रहाणाम् आनयनं भुजकोट्यानयनञ्च प्रतिपादितं वर्तते। स्फुटाध्याये रमज्यासाधनं केन्द्रानयनं भुजकोटिसाधनं ग्रहाणां चरफलसाधनं दिनरात्रिसाधनप्रकारः इत्यादिविषयाः उक्ताः। तदनन्तरं तृतीयाध्याये स्पष्टाधिकारे ग्रहाणां स्तुतीकरणप्रक्रिया संस्कारविधिश्च प्रतिपादितो वर्तते। तत्र प्रोक्तविधिना यत् शीघ्रोच्चेन दलितेन फलेन पूर्वं संस्कृत्य वा ग्रहवतो विदधीतमान्दं येनाखिलेन सकलेन च शीघ्रजेन प्राग्वस्फुटो भवति संस्कृतिभागग्रहस्तदा। आशयः अयं विद्यते यत् प्राग्वत् शीघ्रफलं साध्यं, तस्य अर्धं कृत्वा केन्द्रम् आनीय तस्मात् ततः तत्फलं मध्यग्रहे कुर्यात्। तस्मात् उक्तवत् मन्दफलम् आनीय तस्मात् अर्धं तत्रैव धनं ऋणं वा कृत्वा ततः स्पष्टो भवति। स च ग्रहः चरदलसंस्कारभाग इति, अथवा शीघ्रकर्मफलार्धकरणगते ग्रहे धनं ऋणं वा कृत्वा ततो मन्दफलम् उक्तवत् कृत्वा तत् सकलं करणागते ग्रहे कार्यं, ततः शीघ्रफलम् उत्पाद्य तदपि सकलं तत्रैव उक्तवत् कार्यम्। एवं कर्मत्रयेण स्फुटग्रहो भवति। एवमेव क्रमे त्रिपृष्ठाधिकारे दिक्साधनप्रकारश्च उक्तः। छाया चर साधनं लब्धसाधनं दतांश उन्नतांशादीनां साधनम् इत्यादिविषयाः प्रतिपादिताः विद्यन्ते। चन्द्रग्रहणे सूर्यग्रहणे च ग्रहणोपकरणानाम् आनयनं, ततः ग्रहणे विविधविषयाणां ज्ञानं प्रतिपादितं विद्यते। तदनु पर्वसम्भवाधिकारे राहुबिम्ब अङ्गुलानयनं विशेषतया प्रतिपादितं, यथा शराहता इत्यादिक्रमेण तत्र श्लोके उल्लिखितं विद्यते। तत्र सूत्रं भवति शिष्यधिवृद्धितस्य गोलाध्यायस्य वैशिष्ट्यं। गोलाध्याये च चतुर्दशाध्यायास्सन्ति। तत्रादौ छेद्यकाधिकरणे वर्तते, यत्र छेद्यता
छेद्यकाधिकारो विद्यते यत्र गोलस्य वैशिष्ट्यं प्रतिपादितमस्ति तद्यथा शशधर किरणैर्विना प्रदोषः कुचरहितं ललनाजनस्य वक्षः मधुर रसवर्जितञ्च भोज्यं न किमपि गोलविवर्जितञ्च तन्त्रम् एवं क्रमेण तत्र श्लोके वर्णितं विद्यते पुनश्च तस्मिन् क्रमे खगोलबन्धनं भगोलबन्धनं ग्रहगोलबन्धनञ्च प्रतिपादितं विद्यते तदनु भुवनकोशस्य विन्यासोऽपि अत्र कृतो विद्यते तत्र समेषां भौगोलिकपक्षाणां विवेचनम् अत्र कृतं वर्तते शिष्यधिवृद्धितग्रन्थस्य वैशिष्ट्यं वर्तते यत् तस्मिन् काले विद्यमानानां स्थूलसिद्धान्तानां खण्डनञ्च अस्मिन् विहितं तद्यथा आचार्य आर्यभटेन भूभ्रमणसिद्धान्तः प्रतिपादितः आसीत् परन्तु व्यावहारिकदृष्ट्या तस्य खण्डनं लल्लाचार्येण निरूपितं वर्तते तद्यथा यदि च भ्रमति क्षमा तदा स्वकुलायं कथमाप्नुयुः खगाः ईशवोऽभिनवः सुबुज्झिताः निधनन्तः इति क्रमेण एवं तत्र वर्णितं विद्यते आचार्यलल्लस्य पदव्यवस्थापि सिद्धान्तो किञ्चित् भिन्नो वर्तते तत्र अधो निर्दिष्टक्रमेण पदव्यवस्था उक्ता विद्यते अत्र पश्यन्तु प्रथमपदं द्वितीयपदं तृतीयपदं चतुर्थपदं लल्लमतेन तु किञ्चित् वैपरीत्यम् अस्माभिः द्रष्टुं शक्यते प्रथमपदं तु अन्यत्र विद्यते अनन्तरं द्वितीयपदं ततः तृतीयपदम् अनन्तरं चतुर्थपदम् अत्रेदं वैशिष्ट्यं यत् गाणितीय उपपादने भुजकोटिविषयेषु भेदो वरिवर्ति सारांशिक शिष्यधिवृद्धग्रन्थस्य समीक्षणेन आचार्यवराहमिहिरेण पञ्चसिद्धान्तिकायाः सङ्ग्रहेण तत्र ज्योतिषजगतः महान् उपकारः कृतः तत्काले स्थितानां सिद्धान्तानां वैशिष्ट्यं किं तत्र के च विषयाः निरुक्ताः इति तत्र सम्यक् प्रतिपादितं यतः आर्यभटात् पूर्वं तत्र सिद्धान्तग्रन्थः एव नासीत् केवलं वेदाङ्गज्योतिषमेव अत्यन्तं प्राचीनग्रन्थः तद्विया विहाय अन्यः ज्योतिषग्रन्थः एव नासीत् इत्यादि ये वादाः सन्ति तेषां निराकरणमपि एतेन व्याजेन कृतं विद्यते यतोहि आर्यभटः स्वयमेव स्वग्रन्थे प्राचीनग्रन्थरत्नान् दृष्ट्वा मया आर्यभटसिद्धान्तः अकारी इति स्पष्टं निरूपितं विद्यते तेन एतत् स्पष्टं भवति आर्यभटात् पूर्वमपि अनेके सिद्धान्तग्रन्थाः आसन् किन्तु कालक्रमे ते खिलीभूताः इति स्पष्टं भवति तर्हि ज्योतिषजगति लल्लाचार्यस्य किं वा योगदानं भवेत् तत्र लल्लस्य ग्रन्थस्य वैशिष्ट्यम् इदं विद्यते यद्यपि लल्लात् पूर्वम् आर्यभटेन आर्यभटसिद्धान्तः विरचितः किन्तु काव्यशैल्या तत्र तादृत् रमणीयता तत्र अस्माभिः द्रष्टुं न शक्यते किन्तु लल्लाचार्यैः काव्यदृष्ट्या अत्यन्तं मनोहररीत्या विभिन्नछन्दांसि संयोज्य लल्लधिवृद्धितग्रन्थः निरमायि तत्र च बहवः विशेषाः विचाराः तत्र प्रस्तुताः सन्ति अस्य ग्रन्थस्य निरूपणावसरे इमे विषयाः सर्वेपि अत्र सम्यक् प्रतिपादिताः सन्ति अयं लल्लाचार्यः त्रिस्कन्धमल्लः इति प्रसिद्धः विद्यते ज्योतिषशास्त्रस्य त्रिषु अपि स्कन्धेषु अस्य प्रावीण्यम् आसीत् इति अस्य ग्रन्थस्य दर्शनेन स्पष्टं प्रतिभाति यद्यपि भास्कराचार्याः अनन्तरम् एतेन कृतेषु कुत्रचित् तत्र दोषोद्घाटनं करोति तथापि बहवः गुणाः अपि अस्य शिष्यधिवृद्धिते ग्रन्थे सन्ति इति तु वक्तुम् अस्माभिः निःसंशयं वक्तुं शक्यते यतोहि बहवः नूतनविचाराः तेन अत्र प्रतिपादितास्सन्ति इतः परम् एतस्मिन्
ಶಿಷ್ಯಧಿವೃದ್ಧಿತಗ್ರಂಥೆ ಕೇಕೆ ವಿಚಾರಾಃ ಆಸನ್, ನೂತನತ್ವಂ ಕಿಂ, ಪ್ರತಿಪಾದ್ಯಾಃ ವಿಷಯಾಃ ಕೇ ಇತ್ಯಾದಿಕಂ ವಯಂ ಕಿಂಚಿತ್ ಸಂಕ್ಷೇಪೇಣ ಪಶ್ಯಾಮಃ. ಅಯಂ ಗ್ರಂಥಃ ತಂತ್ರಪರಂಪರಾಯಾಃ ಆದಿಮಗ್ರಂಥಃ ಇತಿ ವಕ್ತುಂ ಶಕ್ಯತೆ. ಆರ್ಯಸಿದ್ಧಾಂತಸ್ಯ ಸಂಸ್ಕಾರರೂಪಃ ಅಯಂ ಗ್ರಂಥಃ ಇತ್ಯಪಿ ವಕ್ತುಂ ಶಕ್ಯತೆ. ಕಿಂಚ ಗ್ರಂಥಸ್ಯ ಅಸ್ಯ ದ್ವೌ ಭಾಗೌ ವರ್ತೇತೆ, ಏಕಃ ಗಣಿತಾಧ್ಯಾಯಃ ಅಪರಃ ಗೋಲಾಧ್ಯಾಯಶ್ಚ. ವಿವಿಧ ಸಿದ್ಧಾಂತಾನಾಂ ಯಥಾ ಚಂದ್ರಶೃಂಗೋನ್ನತೌ ಬಲನಾನಯನೆ ಆಚಾರ್ಯಲಲ್ಲಮತಸ್ಯ ಕಿಂಚಿತ್ ವೈಶಿಷ್ಟ್ಯಂ ವಿದ್ಯತೆ. ಯತೋ ಹಿ ಚಂದ್ರಶೃಂಗೋನ್ನತಿ ಸಾಧನೆ ತೇನ ಉತ್ತರವಜ್ಯಾ ನಿರೂಪಣಂ ಕೃತಂ. ಶಿಷ್ಯಧಿವೃದ್ಧಿತ ಗ್ರಂಥಂ ಅಧಿಕೃತ್ಯ ಸಿದ್ಧಾಂತ ಶಿರೋಮಣೇಃ ಅಪಿ ರಚನಾ ಜಾತಾ ಇತಿ ಅಸ್ಮಾಭಿರ್ವಕ್ತುಂ ಶಕ್ಯತೆ. ಧನ್ಯವಾದಾಃ. ಜಯತು ಭಾರತಂ, ಜಯತು ಜ್ಯೋತಿಷಂ.